ज्ञानीनामभिषेदांसि देवी भगवती सा पलादाकृस्य मोहाय महामाया प्रयच्छति दुर्गे स्मृदा हरसि बीदिमशेषजन्तु स्वस्ते स्मृदां मदिमदीव शुभां ददासि दारिद्र्यदुःखभयहारिणी गात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागतदीनार्तभरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते पयोपस्त्राहिनो देहि दुर्गे देवी नमोऽस्तुते रोगानशेषान् नवकंसितुष्टान् पृष्ठाद्कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताह्याश्रयतां प्रयन्ति सर्वपादप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् ओं श्रीं देवदेवोत्तमसी देवता सर्व अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीमहावाराह्यम्बिकादेवी नमः ओम् इति दुर्गा सप्तश्लोकी समर्पयामि। ओम्।